प्रसीदनमभास्कर दिवाकरनमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्तरधमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापकरं देवं तं सूर्यं प्रणमाम्यहं त्रैलोक्यञ्च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापकरं देवं तं सूर्यं प्रणमाम्यहं गृहीतं तेजसां पुञ्जं वायुराकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आविशं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने नव्याधि शोकदारिद्र्यं सूर्यलोकं च गच्छति सूर्याष्टकं सम्